सचिदानंद सदगुरु साईनाथ महाराज की जय हे उन्हें पंचारती करु से आरती करू साई से आरती करू बाबा से आरती उठा उठाओ उठा बांधव वाड़ू हार

गुणर ब्रह्मचारणाघना स्वामी दत्ता दिगम्बर सिग पोरे भा आपो माता जय देव जय देवावदरसि देवा दूयता धरमादग्नानि नास्ति का ना नहि ना दूविसि निज भजनि धाविसि नालीना सङ्ग्यरूपानि हरसि दीना जयतु सङ्गडरि नरयनि जय जरी देवी तो माता जय जयदेव जय देव यवन स्वरूपी क्या कर्षणद्वादिदले संशय निरसुन्या तद्वैता नामिले गोपी चन्दा मन्दा भोपिनवंशी जन्मुनिलोकातारियदे जयदेव जयदेव दत्ता देवदत्तावदूता हो साई अवदूता सोढुनि गरदवजरणी देवी तो माता जयदेव देव जय देव भेदन तद्वी दावाया यवनाञ्च गाहि गावायासि दादा पुनरपिनरदेहि प्रेमाने यवनाही हिन्दूयवनाहि दा विपकः साई जय देव जय देव दत्तावधूताहु साई अवधूता जोडु निगरदव जरणी देवी तो माथा जय देव जय देव देवा साई नाथापद नत भावे परमाया मोहित जन जण मोचन धणि भावे कृपये सकलाजे सङ्कट निरसावे देशिरी दे द्वत्यश कृष्णाने गावे जय देव जय देव दत्ता अवधूता सा अवधूता जोडुनि गा भावुण्डले कागा का याव

माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविण त्वमेव त्वमेव सर्वं मम देव देव कायेन वाचा मनसेन्द्रियेण बुद्ध्यात्मना वा प्रकृति स्वभाव करोमि अस्य सकलं परस्मै नारायणाय समर्पयामि प्रचुत केशवं रामनारायणं कृष्णकामोदरं वासुदेवं, हरिं श्रीधरं माधवं गोपिकावल्लभं बन्धव जाजके नायकं रामचन्द्रं भजे हरे राम हरे हरि ओम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्ना एव महिमान स यन्त यत्र पूर्वे साध्या सन्ति देवाः राजाधिराजाय प्रसय साहिने नमो वयम् वै श्रवणाय गुर्महे समे कामान् काम कामाय मय्या कामेश्वरो वै श्रवणो दधातु उभे राज वै श्रवणाय महाराजाय नमः महा, ॐ स्वस्ति सा जम्भोजं जंग स्वराजं वैराज्यम् पारवेष्ठाज्यमाधिपत्यमय समन्तवर्याः ईशात् सार्वभौम सार्वुषातादात् परार्दा पृथिव्यै समुद्रपर्यन्ताय ये कराय निेष श्लोकोऽभिगीतो मरुतः परिवेष्टारु मरुतस्या वेक्षकस्य काम विश्वे देवा सभा सद इति श्रीनारायण वासुदेवाय सचितानन्द सद्गुरु जय कुमाराजगीज अनन्तातुलादेकसेरे स्वभावे नमस्कार सा श्री सायिनाथ स्वरावे मणित्वात् पदा नित्यभावे स्वभावे करावे जगा तारुणी नमस्कार सा शांगी सायिनाथा वसे गो सदा लीला विषयात्य लोकान् परि लो जना परि नमस्कार ज्ञानकैवल्लदाता सा नमस्कार साईनाथा वरा लाधराजन् महामानवासा करा साधने साधे भूतसा च

शुकादि गजान्ते समानत्वदेति प्रयागादितीर्थे भजिनं प्रहोता नमस्कार साष्टाङ्गी सायि नाया पदा पाहता गोपवालि सदा रङ्गली चेत् स्वरूपे मिळालि क्रीडास नमस्कार साष्टाङ्गी सायि नाथा मागमा गणे कदा वे करा गोडि देनात्यन्त भावे अविमो राजराकार नमस्कार श्री सायिना प्राशे निद्रा माहुर्देशे ऐसायवादसे वामकरे सुखकारे भक्तावरदसदा सुखकारी देशिल मुक्तिचारी ऐसायवा पाये i श्रुतिसारा अनुषया त्रिकुमारा वा सदा सत्स्वरूपम् चिदानन्दगन्धम् जगन् सम्भवस्थानसंहारेव स्वभक्ते चयामानुषं दर्शयन्तम् नमावेश्वरम् सद्गुरुसायिनाथम् भवद्वान् सरिद्वौ समार्तण्डभिड्यम् वरो वा गीतम् मुनिर्धानगम्यम् जगदव्यापकं निर्मदं निर्गुणम् वा नमावेश्वरम् सद्गुरुसायिनाथम् भवाम् भोजिमदनार्जितानाम् जनानाम् स्वबादाश्रितानां स्वभक्ते प्रियाणा समुद्धारणार्थं गलौ सम्भवन्त नमामेश्वरं सद्गुरु सायिनादम् सदानीं परुक्षस्य मूलाधिवासात् सुहास्राविडं तीप्तमाव्याप्रियन्तल परुक्षादिकं साधयन्त नमामेश्वरं सद्गुरु सायिन सदा कल्पवृक्षस्य धस्यादिमूले भवन भावबुद्ध्या स्वपर्यादि सेवाम् ऋणाङ्गुर्वताम् भोक्तिमुक्ते प्रदन्तम् नमामेश्वरं मामेश्वरम् सद्गुरुम् सायिनाथम् अनेका श्रुतातरजलेलाविदासे समावेशकृते शानभास्वत्प्रभावम् वयेनाम् प्रसन्नात्मभावम् नमामेश्वरम् सद्गुरुसायिनाथम् सदा मे श्रमा राममेवाभिरामम् सदा सर्जनै संस्तुतम् सन्नमद्वे नमामेश्वरं सद्गुरुं सायिनाथम् अजन्माद्यमेकं परं रं न साक्षात् स्वयं सम्भवम राममेवावतीर्णं नमामेश्वरं सद्गुरुं सायिनाथम् श्री साईश कृपा निधे ननुणाम् सर्वार्थ सिद्ध प्रदा युष्मत्पादरजः प्रभाव मतुलम् धातापि वक्ता क्षमः सद्भक्त्या शरणं कृताञ्जलि बुड प्रभु श्रीमत् साई परेश पाद कमलात् नाण्या मम साई रूपधर रागमोत्तमम् भक्त काम विबुध द्रुमम् प्रभुम् माययोपहत चित्त शुद्धे चिन्तयाम्यणि मुदा शरत् सुधांशु प्रतिमम् पत्रम् तव सायिनाथ त्वदेव स्वच्छाययाता स्वच्छाययातापमबाध रोतु उपासनादये वदसाइनाथ सायिनाथ स्तवैरमयोमा सनि नास्तु अस्त्व रमेन्मरुग्मे तव पादयुग्मे भृङ्गयथाब्ज यथाब्जे दुग्धात् अनेकजनमार्वि संशयो वदेद्भवत्पाद श्रमस्व सर्वानपराधपुञ्जकान् प्रसीद साई सद्गुरोधयानिध श्री साई नाथ चरणामृत पूर्ण चित्ता सत्पाद सेव धरता सततञ्च भक्त्या संसार जनरुधौ निर्गतास्ते कैवल्य धाम परमम् सममाप्नुवन्ति श्रोत्रवेतः पठेद्भक्त्या यो नरस्तनमना सदा सद्गुरु सायिना तस्य कृपा पात्रम् भवेद् ध्रुवम् करचरण कृतम् वा कायजम् कर्मजं वा श्रवण नयनजं वा मानसं वापराधम् वेदा वेदम् वा सर्वमेव श्रमस्व जय जय गुरुनाथ श्री प्रभु साईनाथ श्री सचदानंद सदगुरु साईनाथ महाराज के ਜਿਹੜਾ ਆਨੰਦ ਸਤਿ